अहोबिले गारुडशैलमध्ये आवशात्कल्पितसन्निधानं लक्ष्म्या समाधिवामभागं लक्ष्मीः नृसिंहं शरणं सभायै नमः। एकादश दिवसीय अंतर्जालीय तर्कसंग्रह न्यायबोधिन्याः कार्यशालायाः पंचमदिने वयं स्मः। अस्मिन् दिनेपि अस्मान् अनुगृह्णातुम् आगताः अस्माकं नवीनमहोदयाः। तानहं सम्प्रार्थये यथा सौकर्यं पाठयन्तु इति सम्प्रार्थ्य विरमामि। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। लक्षणम् अस्माभिः परिशीलितम्। अनुभवस्यापि लक्षणं स्मृतिभिन्नं ज्ञानम् अनुभवः स च द्विविधः यथार्थ अनुभवः अयथार्थ अनुभवश्च इत्यपि अस्माभिः चिन्तितम्। तत्र यथार्थ अनुभवो नाम कः इति चेत् तद्वती तत्प्रकारकः अनुभवः यथार्थानुभवः इति उक्तम्। अयमपि पाठः ह्यः सञ्जातः, तथापि तत्रैव अद्यापि पाठः वर्तते इति कृत्वा ततः एव आरभ्यते। तद्वती तत्प्रकारकः अनुभवः यथार्थः इति। यथा ज्ञानं तज्ज्ञानं यथार्थज्ञानं प्रमा इति उच्यते। तत्र तच्छब्देन प्रकारीभूतः ज्ञाने यः प्रकारतया भासते सः धर्मः तच्छब्देन संग्राह्यः। तथा च रजते इदं रजतं यत् ज्ञानं जातं तत्र पुरोवर्ती यः अस्ति पदार्थः सः विशेष्यांशः। पुरोवर्तिनि यत् रजतत्वं भासते तत् रजतत्वं प्रकारांशः। तथा च अत्र तच्छब्देन प्रकारीभूतः रजतत्वाख्यः धर्मः संग्राह्यः। तद्वान् रजतत्ववान् रजतपदार्थः अर्थात् पुरोवर्तिपदार्थः। तस्मिन् पुरोवर्तिनि रजतपदार्थे रजतत्वप्रकारकः यः अनुभवः जायते सः प्रमा यथार्थ अनुभवः इति उच्यते। अत्र इदानीं चिन्त्यते तद्वती इत्यत्र सप्तमी विभक्तिः श्रूयते। सप्तम्याः कः अर्थः? तथा च सप्तम्यर्थे विशेष्यत्वे तत्पदार्थस्य तस्य निरूपकत्वसम्बन्धेन अनुभवे अन्वयः। तथा च तद्वत् विशेष्यताकत्वे अनुभवत्वं यथार्थ अनुभवस्य लक्षणम्। समन्वयः क्रियते। रजते इदं रजतम् इति यथार्थानुभवे समन्वयः क्रियते। तत्र तत् नाम रजतत्वं, तद्वत् नाम रजतत्ववत् रजतं पुरोवर्ति पदार्थः सः विशेष्यविधया भासते इति कृत्वा रजतत्ववत् रजतविशेष्यकत्वम् अस्मिन् रजते इदं रजतम् इत्यनुभवे विद्यते। पुनः
तत्रैव रजतत्वप्रकारकत्वमपि विद्यते, पुनः अनुभवत्वमपि विद्यते इति कृत्वा रजतत्ववद् विशेष्यकत्वे सति रजतत्वप्रकारकत्वे सति अनुभवत्वं रजते इदं रजतमिति अनुभवे वर्तते इति कृत्वा लक्षणसमन्वयः अत्र एवम् उपपाद्यते। अत्र कश्चन विचारः तद् रजतत्ववद्विशेष्यकत्वं नाम तद्वद्विशेष्यकत्वं तत्प्रकारकत्वम् अनुभवत्वम् एवमेव लक्षणमुच्यते वा अथवा निरूप्य निरूपकभावं योजयित्वा तद्वन्निष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशालित्वे सति अनुभवत्वम् इति लक्षणार्थः वर्ण्यते वा इति कश्चन प्रश्नः। किमर्थम् अयं प्रश्नः समागतः इति चेत् यथाश्रुत अर्थः नाम तद्वद्विशेष्यताकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वम् इति यदि एवमेव स्वीक्रियते अतिव्याप्तिर्भवति। कुत्र इति चेत् रङ्गं रजतम् इति क्रमेण यत्र अस्ति तत्र रजतरङ्गे इति अनुभवः सञ्जातः। वस्तुतः पुरतः अस्ति रङ्गं रजतम् इति क्रमेण पदार्थद्वयमस्ति। तत्र अस्माकं भ्रमः जातः, रङ्गांशे रजतत्वभ्रमः, रजतांशे रङ्गत्वभ्रमः जातः, तथा च रजतरङ्गे स्तः इति एवम् अस्माकम् अनुभवः सञ्जातः। सः अनुभवः भ्रमात्मकः अनुभवः। तत्र उक्तप्रमालक्षणस्य समन्वयात् अतिव्याप्तिर्भवति इति काचित् चिन्ता अत्र। तदर्थं लक्षणार्थः परिष्करणीयः इति अभिप्रायः। कथम् अतिव्याप्तिर्भवति इति सम्यक् सावधानं श्रोतव्यं। पुरतः अस्ति रङ्गं रजतम् इति पदार्थद्वयमस्ति। अस्माकम् अनुभवः जातः रङ्गरजते इति अनुभवः जातः। तत्र उक्तरीत्या भवद्भिः तच्छब्देन यदि रङ्गत्वं गृह्यते गृह्यताम्, तर्हि रङ्गत्ववत् रङ्गम् अस्मिन् समूहालम्बने भ्रमात्मक अनुभवे रङ्गमपि विशेष्यतया भासते, रजतमपि विशेष्यतया भासते। रङ्गत्वमपि प्रकारतया भासते, रजतत्वमपि प्रकारतया भासते। कुत्र किं भासते इति तु अत्र विवेकः अस्माकं नास्ति। सः अत्र एतावता न उपपादितः। परन्तु रङ्गं रजतम् एतद् विशेष्यद्वयमपि भासते, रङ्गत्वं रजतत्वम् एतद् प्रकारद्वयमपि भासते। इदानीं तच्छब्देन यदि रङ्गत्वं परिगृह्यते गृह्यताम्, रङ्गत्ववत् रङ्गं तद्विशेष्यकत्वम् अस्मिन् भ्रमात्मक अनुभवे अस्ति। पुनः तत् रङ्गत्वं तत्प्रकारकत्वमपि अस्मिन् हाँ नवीन महाभागा इदानीं इदानीं पश्यन्तु कैमरा भवति भवतां कैमरा ओपन् कुर्वन्तु श्रूयते श्रूयते सम्यक् श्रूयते किं मध्ये न श्रुतं वा हाँ मध्ये न श्रुतं भवतां कनेक्टिविटी प्राब्लम् इति मन्ये एकं क्षणम् इदानीं स्पष्टतया श्रूयते खलु आम् स्पष्टतया श्रूयते
वीडियो न आगच्छति वा? रङ्गं रजतम् एतदुभयम् अस्ति। तत्र रजतरङ्गे इति अनुभवः अस्माकं सञ्जातः। तत्र रङ्गत्ववद् विशेष्यकत्वमपि अस्ति, रङ्गत्वप्रकारकत्वमपि अस्ति। यदि तत्शब्देन रजतत्वं भवद्भिः गृह्यते तर्हि रजतत्ववद् रजतविशेष्यकत्वमपि अस्ति, रजतत्वप्रकारकत्वमपि अस्ति इति कृत्वा तद्वत् विशेष्यकत्वे सति तत्प्रकारकत्वे सति अनुभवत्वम् एतादृशसमूहालम्बनं भ्रमे वर्तते इति अतिव्याप्तिः। अतः एतत् अतिव्याप्तिवारणाय निरूप्य निरूपकभावघटिततया यथार्थानुभवलक्षणं वर्णनीयम्। किं तत् इति चेत् तद्वन्निष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशालित्वे सति अनुभवत्वं यथार्थानुभवस्य लक्षणम् इति उच्यते। अत्र तत्शब्देन गृह्यतां प्रकारीभूतः धर्मः रङ्गत्वं गृह्यताम्। रङ्गत्ववत् रङ्गं तन्निष्ठविशेष्यतानिरूपिता प्रकारता कुत्र अस्ति इति चेत् किं जातं, क्रमशः रङ्गं रजतम् इति पदार्थद्वयमस्ति। तत्र अस्माकं रजतरङ्गे इति अनुभवः जातः। नाम रङ्गं रजतत्वप्रकारेण भासते इत्यर्थः। यद्यपि रङ्गमस्ति, विशेष्यमस्ति, तदंशे कः प्रकारविधया भासते इत्युक्तौ रङ्गत्वं भासते, न तदंशे रजतत्वं भासते। तथा च रङ्गत्ववत् रङ्गं तन्निष्ठविशेष्यतानिरूपिता या प्रकारता इत्युक्तौ रङ्गत्वनिष्ठप्रकारता न भवति, अपि तु रजतत्वनिष्ठप्रकारता भवति। तथा च तत्शब्देन भवद्भिः रङ्गत्वं यदि गृह्यते तद्वत् रङ्गं तन्निष्ठविशेष्यतानिरूपिता तन्निष्ठप्रकारता भवति वा इति चेत् न भवति। कुतः? तत्शब्देन रङ्गत्वस्य उपादानात् तन्निष्ठाया प्रकारता, रङ्गत्वनिष्ठाया प्रकारता सा तावत् रङ्गत्ववन्निष्ठविशेष्यतानिरूपिता न भवति इति कृत्वा तद्वन्निष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशालित्वे सति अनुभवत्वं यथार्थानुभवत्वम् एतादृशसमूहालम्बनं भ्रमे नास्ति इति न अतिव्याप्तिः। इदानीं पङ्क्तिसमन्वयः क्रियते। यथार्थानुभवं लक्षयति तद्वत् तथा च तद्वद्विशेष्यकत्वे सति तत्प्रकारक अनुभवत्वं यथार्थानुभवस्य लक्षणम्। उदाहरणं रजते इदं रजतमिति ज्ञानम्। पश्यन्तु, तस्मिन् ज्ञाने किमस्ति? तत्शब्देन रजतत्वं यदि गृह्यते तर्हि रजतत्ववद् विशेष्यकत्वे सति रजतत्वप्रकारकत्वे सति ज्ञानत्वम् अस्ति इति कृत्वा लक्षणसमन्वयः। अस्य निष्कर्षः किमिति कर्तव्यः? तद्वन्निष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशालित्वे सति अनुभवत्वम् इति निष्कर्षः करणीयः। यदि न क्रियते अन्यथा यथाश्रुते, यथाश्रुते नाम तद्वद्विशेष्यकत्वे सति तत्प्रकारक अनुभवत्वम् इति यथाश्रुतमेव अर्थः स्वीक्रियते चेत् किं भवति? रङ्गं रजतम् इति क्रमेण वर्तते। तत्र रङ्गरजतयोः इमे रजतरङ्गे इति समूहालम्बनं भ्रमः जातः। तस्मिन् भ्रमे अतिव्याप्तिर्भवति, उक्तलक्षणस्य अतिव्याप्तिर्भवति। कथं? तत्रापि तस्मिन् भ्रमेपि किमस्ति? रजतत्ववत् रजतविशेष्यकत्वमपि अस्ति, रजतत्वप्रकारकत्वमपि अस्ति। कथमस्ति? रजतत्ववत् रजतं तदपि तत्र विशेष्यविधया भासते। रजतत्वं प्रकारः सोऽपि
तत्र प्रकारविधया भासते इति कृत्वा किं जातं रजतत्वप्रकारकत्वमपि अस्ति रजतत्ववद् विशेष्यकत्वमपि अस्ति इति कृत्वा तस्मिन् भ्रमे अतिव्याप्तिः। अतः किं कर्तव्यम् इति चेत् उक्तनिष्कर्षे न अतिव्याप्तिः। कुतः? पश्यन्तु, रजतत्वं प्रकारः रजतं विशेष्यं सत्यम्, एतत् उभयमपि तत्र भासते, परन्तु कुत्र किं भासते? रङ्गे रजतत्वं प्रकारविधया भासते, रजते रङ्गत्वं प्रकारविधया भासते। रङ्गे रजतत्वं प्रकारविधया न भासते, रजते रजतत्वं प्रकारविधया न भासते। तथा च रङ्गनिष्ठाया विशेषता तन्निरूपिताया प्रकारता नाम रङ्गत्वनिष्ठप्रकारता न भवति, अपि तु रजतत्वनिष्ठप्रकारता भवति। इति कृत्वा रङ्गत्ववत् रङ्गनिष्ठ विशेष्यता निरूपित रङ्गत्वनिष्ठप्रकारता न भवति इति कृत्वा तत्र न अतिव्याप्तिः। श्रूयते खलु भवताम्? श्रूयते श्रूयते। रजतत्वनिष्ठाया प्रकारता सा तावत् रजतत्ववत् रजतनिष्ठविशेष्यता निरूपिता न भवति। एवं रङ्गत्वनिष्ठाया प्रकारता सापि रङ्गत्ववत् रङ्गनिष्ठविशेष्यता निरूपिता न भवति। किन्तु तर्हि किं किं भासते तत्र इति चेत् समूहालम्बनं भ्रमे रङ्गे रजतत्व अवगाहनं भवति इति कृत्वा रङ्गनिष्ठविशेष्यता निरूपिता प्रकारता रजतत्वनिष्ठप्रकारता न तु रङ्गत्वनिष्ठप्रकारता। एवमेव रजतांशे रङ्गत्व अवगाहनात् रजतनिष्ठविशेष्यता निरूपिता प्रकारता रङ्गत्वनिष्ठप्रकारता भवति, न तु रजतत्वनिष्ठप्रकारता इति कृत्वा किम् उक्तप्रमालक्षणस्य निरूप्य निरूपकभाव आपन्न प्रमालक्षणस्य उक्तसमूहालम्बनभ्रमे न भवति। समूहालम्बनभ्रमे असत्वात् तत्र न अतिव्याप्तिः इति एवं योजना। तत्र समूहालम्बनं भ्रमः इति बहुवारम् उक्तं। किं तत् समूहालम्बनं नाम चेत् अनेकमुख्यविशेषताशालिज्ञानं समूहालम्बनज्ञानं। यस्मिन् ज्ञाने अनेके विशेष्यांशाः प्रतीयन्ते तथाविधं ज्ञानं समूहालम्बनज्ञानम् इति उच्यते। नानामुख्यविशेषताशालिज्ञानं समूहालम्बनज्ञानं। यथा घटपटौ एवं रङ्गरजते इत्येवं ज्ञानं यद्वर्तते तत्र विशेष्यद्वयं भासते। तथा च विशेष्यद्वयं भासते इति कृत्वा विशेष्यता द्वय अवगाहि ज्ञानं ततो। तर्हि तथाविधज्ञानं समूहालम्बनज्ञानम् इति उच्यते। नानामुख्यविशेष्यताशालिज्ञानं समूहालम्बनम्। इतः परम् अयथार्थानुभवः उक्तरीत्यैव चिन्तनं कर्तव्यं। तदभाववति तत्प्रकारकः अनुभवः अयथार्थः इति। आपाततः समन्वयः क्रियते। तच्छब्देन ज्ञानांशे यः प्रकारः ज्ञाने यः प्रकारः वर्तते स एव तच्छब्देन स्वीकर्तव्यः। उदाहरणार्थम् अस्माकं रङ्गे रजतभ्रमः जातः, रङ्गे रजतज्ञानं जातम्। इदं रजतम् इति रङ्गे तज्ज्ञानं जातं। तत्र इदमिति पुरोवर्ती अंशः रजतत्वं तत्र प्रकारः। तथा च तच्छब्देन रजतत्वं गृह्यते। तदभावः रजतत्वाभावः। तदभावः नाम रजतत्वाभावः। तद्वान्
नाम रङ्गपदार्थः। तथा च रजतत्वाभाववती रङ्गे रजतत्वप्रकारकं ज्ञानं यज्जातम् अस्माकं तज्ज्ञानं भ्रमः इति उच्यते। तदेव तदभाववती तत्शब्देन प्रकारः ग्राह्यः। तदभाववती प्रकाराभाववती प्रकारावगाही ज्ञानं यदस्ति तद् भ्रमः। ज्ञानीयप्रकारः यः अस्ति तदभाववती प्रकारकं ज्ञानं यदस्ति तद् भ्रमः अयथार्थः अप्रमा इति उच्यते। अयथार्थानुभवं लक्षयति तदभाववती इति। अत्रापि पूर्ववत् निरूप्य निरूपक भाव आपन्नतया लक्षणं परिष्करणीयं। नाम तदभाववन्निष्ठ विशेष्यता निरूपित तन्निष्ठ प्रकारताशालित्वे सति ज्ञानत्वम् अयथार्थ अनुभवस्य लक्षणम् इति वक्तव्यम्। अन्यथा रङ्गं रजतम् इति पदार्थद्वयमस्ति। तथैव ज्ञानमपि जातम् अस्माकं रङ्गरजते इति परमात्मकज्ञानमेव जातम्। अस्मिन् ज्ञाने यथाश्रुत भ्रमलक्षणस्य समन्वयात् अस्यां प्रमायाम् अतिव्याप्तिः भवति इति उच्यते। कथमिति चेत् यथाश्रुतार्थः कः? अत्रापि सप्तम्यर्थः विशेष्यकत्वमर्थः। तथा च कः अर्थः फलति? तदभाववन्निष्ठविशेष्यताकत्वे सति तन्निष्ठप्रकारताकत्वे सति अनुभवत्वम् अयथार्थानुभवस्य लक्षणम् इति एवं फलति। इदानीं पश्यन्तु, रङ्गं रजतम् इति पदार्थद्वयं क्रमेण वर्तते। तत्र रङ्गांशे रङ्गत्वमेव अवगाहते, रजतांशे रजतत्वमेव अवगाहते। तथा च रङ्गरजते इत्येव ज्ञानं परमात्मकज्ञानं तत्र जातम्। इदानीं रङ्गं तावत् रजतत्वाभाववत् भवति वा न वा? भवति। तत्र अस्मिन् समूहालम्बनप्रमायाम् अस्यां समूहालम्बनप्रमायां रङ्गं भासते, रजतं भासते, रङ्गत्वं भासते, रजतत्वमपि भासते। रङ्गं रङ्गं नाम किं? रजतत्वाभाववत् रङ्गं भासते। रजतं नाम किं? रङ्गत्वाभाववत् रजतं भासते इति अर्थः स्वीकरणीयः। तथा च किम् आगतम्? अस्मिन् ज्ञाने नाम अस्मिन् समूहालम्बन परमात्मकज्ञाने तत्शब्देन रजतत्वं यदि गृह्यते, रजतत्वाभाववत् रङ्गं तत्र विशेष्यविधया भासते इति कृत्वा रजतत्वाभाववत् विशेष्यकत्वम् अस्मिन् परमात्मकज्ञाने वर्तते। एवमेव रजतत्वं प्रकारतया भासते इति कृत्वा रजतत्वप्रकारकत्वमपि अस्ति। तर्हि किमागतं? तदभाववद् विशेष्यकत्वे सति तत्प्रकारकत्वरूपम् अयथार्थानुभवत्वम् अस्मिन् परमात्मकज्ञाने वर्तते इति कृत्वा अतिव्याप्तिः इति काचित् आशंका। एतत् आशंकावारणार्थं किं क्रियते इत्युक्तौ निरूप्य निरूपक भावापन्न अयथार्थानुभवलक्षणम् अत्र उच्यते। किं तत् कथं चेत् तदभाववन्निष्ठ विशेष्यता निरूपित तन्निष्ठप्रकारताशालित्वे सति अनुभवत्वम् अयथार्थानुभवस्य लक्षणम् इति। अत्र तत् नाम स्वीक्रियतां रजतत्वं तदभाववत् रङ्गम्। अस्मिन् परमात्मकज्ञाने रङ्गे रङ्गत्वमेव प्रकारतया भासते। तथा च इदं ज्ञानं किं जातम् इत्युक्तौ रङ्गनिष्ठविशेष्यता निरूपित रङ्गत्वनिष्ठप्रकारताशालि ज्ञानं। तथा च तदभाववत् तत् रजतत्वं तदभाववत् रङ्गं तन्निष्ठविशेष्यता निरूपिता रजतत्वनिष्ठप्रकारताशालि ज्ञानं भवति वा इति चेत् न भवति। तर्हि किं भवति? रङ्गनिष्ठ नवीन महाभागाः सन्ति वा?
तर्हि किं भवति इति चेत् तत् रजतत्वं रजतत्वाभावत् रङ्गं तन्निष्ठविशेष्यतानिरूपित तन्निष्ठविशेष्यतानिरूपित प्रकारता नाम का प्रकारता भवति अत्र रङ्गत्वनिष्ठप्रकारता एव भवति रजतत्वनिष्ठप्रकारता न भवति इति कृत्वा अत्र तदभावनिष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशालित्वे सति अनुभवत्वरूप अयथार्थानुभवत्वम् अस्मिन् परमात्मकज्ञाने नास्ति इति कृत्वा न अतिव्याप्तिः। पंक्तिः पठ्यते समन्वयश्च क्रियते अयथार्थानुभवं लक्षयति तदभाववति इति। अत्रापि पूर्ववत् तदभावमन्निष्ठविशेष्यतानिरूपित तन्निष्ठप्रकारताशालि ज्ञानत्वं विवक्षणीयम्। अन्यथा रङ्गरजतयोः रङ्गं रजतमिति क्रमेण वर्तते तत्र इमे रङ्गरजते इति प्रमात्मकज्ञानमेव जातं। तत्र प्रमात्मकज्ञानं समूहालम्बनात्मकं ज्ञानमस्ति इदं। तथा च तथाविध समूहालम्बनात्मक प्रमायाम् अतिव्याप्तिः दीयते कदा निरूप्य निरूपक भाव अनापन्नं भ्रमलक्षणम् उच्यते चेत् किं तत् इति चेत् तदभाववत् विशेष्यताकत्वे सति तन्निष्ठप्रकारताकत्वे सति अनुभवत्वम् इति भ्रमलक्षणं यदि उच्यते तर्हि एतादृशसमूहालम्बनप्रमायाम् अतिव्याप्तिः। कथम् इति चेत् एतत् समूहालम्बनस्य रङ्गरजत उभयविशेष्यकत्वमस्ति। एकं स्वीक्रियताम् तत् नाम रङ्गत्वं तदभाववत् रजतं तद्विशेष्यकत्वमस्ति। अत्र किं भोः शक्यते पाठयितुं शक्यते अन्यस्य ध्वनिः आगतः शक्यते भवताम्। तथा च तत् नाम रङ्गत्वं तदभाववत् रजतं तद्विशेष्यकत्वम् अस्मिन् समूहालम्बनप्रमाय अस्मिन् समूहालम्बनप्रमात्मकज्ञाने विद्यते। अथवा तत् नाम रजतत्वं तदभाववत् रङ्गं तद्विशेषकत्वमपि अस्मिन् समूहालम्बनप्रमात्मकज्ञाने वर्तते इति कृत्वा उभयविशेष्यकत्वम् अस्ति। तत्र रजतत्वरङ्गत्व उभयप्रकारकत्वञ्च अस्ति इति कृत्वा पश्यन्तु रजतत्वाभावत् रङ्गं तद्विशेष्यकत्वं पुनः रजतत्वप्रकारकत्वं च वर्तते इति अतिव्याप्तिः। अथवा रङ्गत्वाभावत् रजतं तद्विशेष्यकत्वे सति रङ्गत्वप्रकारकत्वं च वर्तते इति कृत्वा अत्र समूहालम्बनं भ्रमे अतिव्याप्तिः। यदि निष्कर्ष क्रियते निरूप्य निरूपक भाव घटिततया यदि भ्रमलक्षणम् अस्माभिः उच्यते चिन्त्यते तदा न अतिव्याप्तिः। कथम् तत्र तत्शब्देन रङ्गत्वं गृह्यताम् तदभाववत् रजतं तन्निष्ठ विशेष्यतानिरूपिता प्रकारता रजतत्वनिष्ठप्रकारता एव भवति न तु रङ्गत्वनिष्ठप्रकारता। अथवा तत् नाम रजतत्वं गृह्यताम् रजतत्वाभावत् रङ्गं तन्निष्ठविशेष्यतानिरूपिता प्रकारता रङ्गत्वनिष्ठप्रकारता एव भवति न तु रजतत्वनिष्ठप्रकारता इति कृत्वा निरूप्य निरूपक भावापन्नं यत् भ्रमलक्षणं तत् प्रमायां न गच्छति इति कृत्वा न अतिव्याप्तिः। निष्कर्षे तु रजतांशे रजतत्व अवगाहित्वेन रङ्गांशे रङ्गत्व अवगाहित्वेन च रजतत्वप्रकारता या विद्यते सा तावत् रजतत्वाभाववद् रङ्गनिष्ठविशेषता निरूपिता न भवति। एवं रङ्गत्वनिष्ठाया प्रकारता अस्ति सा च प्रकारता रङ्गत्वाभाववद् रजतनिष्ठविशेष्यता निरूपिता न भवति इति कृत्वा
न अतिव्याप्तिः। अस्य भ्रमलक्षणस्य उदाहरणं समन्वयः कुत्र करणीयः इति चेत् शुक्तौ इदं रजतम् इति ज्ञानम् अथवा रङ्गे इदं रजतम् इति ज्ञानं तथाविध भ्रमे समन्वयः करणीयः इति अत्र उच्यते। तथा च एतावता अस्माभिः किम् अवलोकितम् इत्युक्तौ ज्ञानं द्विविधं स्मृतिः अनुभवः तत्रापि अनुभवः द्विविधः यथार्थानुभवः अयथार्थानुभवः इति। तत्र यथार्थानुभवस्य प्रभेदाः इदानीम् उच्यन्ते। यथार्थानुभवश्चतुर्विधः प्रत्यक्षम् अनुमितिः उपमितिः शाब्दः इति चतुर्विधः यथार्थानुभवः विद्यते। नाम प्रत्यक्षात्मकः यथार्थानुभवः इति एकः, अनुमित्यात्मकः यथार्थानुभवः इति द्वितीयः, उपमित्यात्मकः यथार्थानुभवः इति तृतीयः, शाब्दात्मकः यथार्थानुभवः इति चतुर्थः। आहत्य चतुर्विधः यथार्थानुभवः विद्यते। तदेव उच्यते यथार्थानुभवं विभजते। यथार्थानुभवः कति अस्ति इति अत्र विभज्यते चतुर्विध इति। इदानीं यथार्थानुभवश्चतुर्विधः इति उक्तम्। यथार्थानुभवकारणमपि चतुर्विधं। कथं? प्रत्यक्षकारणं प्रत्यक्षम्, अनुमितिकरणम् अनुमानम्, उपमितिकरणम् उपमानम्, शाब्दकरणं शब्दः। तथा च करणान्यपि यथार्थानुभवः चतुर्विधश्चेत् तत्करणान्यपि चतुर्विधान्येव। तत्करणमपि चतुर्विधं प्रत्यक्षानुमान उपमान शब्दभेदात् इति। न्यायबोधिनी तत्करणमिति फलीभूतं कार्यं फलमिति उच्यते, करणं कारणमिति उच्यते। तत्र फलीभूतं यत् प्रत्यक्षं तत्र किञ्चित् सावधानं चिन्तनीयं। यथार्थानुभवः चतुर्विधः इति सन्दर्भे प्रत्यक्षम् इति उक्तं। तत्करणमपि चतुर्विधम् इत्यत्रापि प्रत्यक्षम् इति उक्तं। कथं भोः प्रत्यक्षम् एव फलमपि भवति करणमपि कथं भवति इत्युक्तौ अस्माभिः किञ्चित् चिन्तनीयं। यथा एक एव शब्दः पचनम् इति शब्दः पाककरणेपि उपयुज्यते भावार्थेपि उपयुज्यते, पाकक्रियायामपि पचनम् इति शब्दः उपयुज्यते। अधिकरणेपि अस्माभिः पचनम् इति शब्दः यथा उपयुज्यते तथैव प्रत्यक्षम् इति शब्दः करणेपि उपयुज्यते कार्येपि उपयुज्यते। प्रत्यक्षं कार्ये उपयुज्यमानः प्रत्यक्षशब्दः किं परः इत्युक्तौ प्रत्यक्षज्ञानपरः। करणे उपयुज्यमानः प्रत्यक्षशब्दः यः वर्तते सः इन्द्रियपरः। तथा च फलीभूतं यत् प्रत्यक्षं प्रत्यक्षज्ञानं तत्करणं फलीभूतं यत् प्रत्यक्षादि नाम प्रत्यक्षम् अनुमानम् उपमानं शब्दः तत्करणमपि चतुर्विधम् इत्यर्थः। तत् नाम तच्छब्दस्य अर्थः उच्यते। तत् नाम इतः पूर्वं किं प्रक्रान्तं चतुर्विधः यथार्थानुभवः इतः पूर्वं प्रक्रान्तः। तर्हि तत्करणं नाम चतुर्विध यथार्थानुभवस्य करणानि विवक्ष्यन्ते इति तात्पर्यमत्र। प्रत्यक्षादि चतुर्विध प्रमाणानां नाम करणं यदुच्यते तत् प्रमाणम् इति उच्यते। यथार्थानुभवः प्रमा। तर्हि प्रत्यक्षप्रमां प्रति करणं यदस्ति प्रत्यक्षं तत् प्रमाणम्। अनुमिति प्रमां प्रति करणं यदस्ति अनुमानं तदपि प्रमाणम्। उपमिति प्रमां प्रति करणं यदस्ति तदपि उपमानमपि प्रमाणम्। शाब्दप्रमां प्रति करणं यदस्ति शब्दः तदपि प्रमाणम्। तर्हि प्रत्यक्षादि चतुर्विध प्रमाणानां प्रत्यक्ष अनुमान उपमान शब्दानां चतुर्विध प्रमाणानां प्रमाकरणत्वं
सामान्यलक्षणं प्रमाणत्वं नाम किं प्रमाकरणत्वं प्रमाणत्वं प्रमाकरणत्वं प्रमाणत्वम् इति अत्र उच्यते। एतत्तु सामान्यलक्षणम्। एकैकप्रमाणस्य नाम प्रत्यक्षप्रमाणस्य किं लक्षणम्, अनुमानप्रमाणस्य किं लक्षणम्, उपमानप्रमाणस्य किं लक्षणं, शब्दप्रमाणस्य किं लक्षणम् इति क्रमेण अस्माभिः तत्र तत्र चिन्त्यते। यथा आप्तवाक्यं शब्दः इति यदा उच्यते तर्हि आप्तवाक्यत्वं शब्दप्रमाणस्य लक्षणम् इति अवगम्यते। लिङ्गपरामर्शो अनुमानम् इति अस्ति, अथवा अनुमितिकरणम् अनुमानम् इति अस्ति। तत्र अनुमानप्रमाणस्य लक्षणं किम्, अनुमितिकरणत्वम् अनुमानप्रमाणस्य लक्षणम्, उपमितिकरणम् उपमानम् इति उच्यते। तत्र उपमानप्रमाणस्य किं लक्षणम्, उपमितिकरणत्वम् उपमानप्रमाणस्य लक्षणम् इति अग्रे तत्र तत्र सन्दर्भे वक्ष्यते। एकैकप्रमाणलक्षणं तु वक्ष्यते प्रत्यक्षज्ञानकरणं प्रत्यक्षम् इति। प्रत्यक्षज्ञानकरणत्वं प्रत्यक्षप्रमाणस्य लक्षणम् इति तत्र तत्र सन्दर्भे अस्माभिः उच्यते। यतावता यथार्थानुभवः चतुर्विधः तत्करणमपि चतुर्विधम् इति पाठः समाप्तः। तत्करणं करणम् इति उच्यते। किन्नाम करणम् इति विचारः आरभ्यते। किन्नाम करणम् इति चेत् असाधारणं कारणं करणम्। अहं सम्पूर्णं न्यायबोधिं पठामि, ततः परम् अर्थम् अत्र कथयामि। करणलक्षणमाह असाधारणमिति। व्यापारवत् असाधारणं कारणं करणम् इत्यर्थः। असाधारणत्वञ्च कार्यत्व अतिरिक्त धर्मावच्छिन्न कार्यता निरूपित कारणताशालित्वम् असाधारणत्वम्। यथा दण्डादेः घटादिकं प्रति असाधारण कारणत्वम्। कार्यत्व अतिरिक्तः घटत्वादिरूपः यो धर्मः तदवच्छिन्न कार्यता घटे तन्निरूपित कारणता दण्डे। अतः घटं प्रति दण्डः असाधारण कारणम्। भ्रम्यादिरूप व्यापारवत्वाच्च करणम्। साधारणत्वञ्च कार्यत्वावच्छिन्न कार्यता निरूपित कारणताशालिपम्। ईश्वर अदृष्टादेः कार्यत्वावच्छिन्नं प्रत्येव कारणत्वात् साधारण कारणत्वम् इति। असाधारणं कारणं करणम् इति अस्ति। इतोपि एकः अंशः अत्र योजनीयः। व्यापारवत् असाधारणं कारणं करणम् एतदेव करणलक्षणं। व्यापारवत्वे सति असाधारणकारणत्वं करणस्य लक्षणम्। व्यापारवत्वं नाम व्यापारजनकत्वम् इत्यर्थः। जनकतासम्बन्धेन व्यापारवत्वं, तथा च व्यापारजनकत्वम् इति अर्थः। तथा च व्यापारजनकत्वे सति असाधारणकारणत्वं करणस्य लक्षणम्। असाधारणकारणत्वम् इति विवरणात् पूर्वं साधारणकारणत्वं किन्नाम इति आदौ चिन्तयामः। तत्र पश्यन्तु, घटः इति कश्चन पदार्थः। तस्मिन् पदार्थे घटत्वम् इति कश्चन धर्मः विद्यते, कार्यत्वम् इति कश्चन धर्मः विद्यते। कार्यत्वं नाम उत्पत्तियोग्यत्वम् इत्यर्थः, जन्यत्वम् इत्यर्थः।
कार्यत्वं नाम प्रागभावप्रतियोगित्वम्, उत्पत्तियोग्यत्वं, जननयोग्यत्वम्, एतदेव कार्यत्वम् इति उच्यते। इदानीं घटे उत्पत्तियोग्यत्वम् अथवा जननयोग्यत्वम् अथवा प्रागभावप्रतियोगित्वरूपं कार्यत्वं घटे विद्यते। तत्रैव घटे घटत्वमपि अस्ति। अत्र पश्यन्तु, कः उभयोर्मध्ये साधारणधर्मः कः असाधारणधर्मः कः इति चेत् घटत्वम् एव घटस्य असाधारणधर्मः, कार्यत्वं तावत् सामान्यधर्मः। इदानीं कार्यत्वेन रूपेण घटं प्रति कारणं किम् इति चेत् ईश्वरः अदृष्टम् इति। एवं रीत्या साधारणकारणानि कानिचन सन्ति, 8 साधारणकारणानि सन्ति इति तत्र उच्यते। ईश्वरः स्वीक्रियतां प्रसिद्धम्। ईश्वरः जगदेव सृजति। तत्र जगत्वेन रूपेण घटमपि सृजति, पटमपि सृजति ईश्वरः, न तु एकैकं विशिष्य सृजति सः। घटस्य सृष्टिनिमित्तम् ईश्वरः अत्र नागच्छति। प्रपञ्चत्वेन रूपेण, कार्यत्वेन रूपेण घटं सृजति ईश्वरः। तर्हि कार्यत्वेन रूपेण घटं प्रति कारणं यदस्ति तत् साधारणकारणम् इति उच्यते। घटत्वेन रूपेण घटं प्रति यत् कारणं दण्डचक्रकुलालादिकं तद् असाधारणकारणम् इति उच्यते इति आदौ सम्यक् स्पष्टतया ज्ञातव्यम्। इदानीं परिष्कारं प्रति गच्छामः। घटनिष्ठा कार्यता, सा च कार्यत्वावच्छिन्ना, तथा च कार्यत्वावच्छिन्नं प्रति कारणं यदस्ति तत् साधारणकारणम्। कार्यत्व अतिरिक्तः यो धर्मः घटत्वपटत्वादिरूपः तदवच्छिन्न कार्यतानिरूपितकारणता असाधारणकारणता सा च दण्डादौ अस्ति। तत् कार्यत्व अतिरिक्तः धर्मः घटत्वं, तथा च घटत्वेन रूपेण घटं प्रति कारणमस्ति दण्डः, चक्रं, कुलालः। तथा च कार्यत्व अतिरिक्त धर्मावच्छिन्न कार्यतानिरूपित कारणत्वम् असाधारणकारणत्वं, कार्यत्वावच्छिन्न कार्यतानिरूपित कारणत्वं साधारणकारणत्वम् इति आदौ अस्माभिः अवगन्तव्यम्। इदानीं पश्यन्तु, दण्डः करणं कथं? कार्यत्व अतिरिक्तः धर्मः घटत्वं, तदवच्छिन्ना कार्यता घटनिष्ठा कार्यता, तन्निरूपिता कारणता दण्डे अस्ति। पुनः दण्डः किं करोति इत्युक्तौ चक्रभ्रमणादिकं जनयित्वा ततः परं घटं जनयति। तर्हि चक्रभ्रमणादिरूपव्यापारजनकत्वमपि दण्डे विद्यते इति कृत्वा व्यापारजनकत्वे सति असाधारणकारणत्वम् एतद् दण्डे अस्ति इति कृत्वा दण्डः घटं प्रति असाधारणकारणम् इति उच्यते इति अस्य न्यायबोधिनी वाक्यस्य समग्रस्य अर्थः अयम्। सन्देहः अस्ति चेत् अनन्तरं वाट्सप् मध्ये प्रष्टव्यम्। अतः पङ्क्तिः तावत् पूर्वं पठिता अस्माभिः, अग्रे गम्यते। इदानीम् असाधारणं कारणं करणम् इति उक्तं। तत्र करणम् इति पूर्वं यथार्थत्करणमपि चतुर्विधम् इत्यत्र करणं नाम इति जिज्ञासा आसीत् अस्माकं। तत्र एकः न्यायः अस्ति, किं घटकज्ञाने सत्येव घटितज्ञानं भवति, अथवा वाक्यार्थज्ञाने पदार्थज्ञानं कारणं, तथा च तत्करणमपि चतुर्विधम् इति वाक्यार्थज्ञानम् अपेक्षितं चेत् तद्घटकीभूतः यः पदार्थः करणत्वपदार्थः तज्ज्ञानम् आवश्यकमिति कृत्वा करणलक्षणं तत्र निरूपितम्। इदानीं करणलक्षणं ज्ञातव्यं चेत् तत्र कारणत्वज्ञानम् आवश्यकम् अस्माकं। तथा च कारणं नाम किम् इति कथयिष्यति। कार्यनियतपूर्ववृत्तिकारणम् इति।
पङ्क्तिः पठ्यते कार्यनियतपूर्ववृत्ति कारणं कारणं लक्षयति कार्यनियते इति कार्यं प्रति नियतत्वे सति पूर्ववृत्तित्वं नियतत्वविशेषण अनुपादाने पूर्ववर्तिनः रासभादेरपि घटादिकारणत्वं स्यात् अतः नियतत्वे सति इति विशेषणम् नियतपूर्ववर्तिनः दण्डरूपादेरपि घटकारणत्वं स्यात् अतः अनन्यता सिद्धपदमपि कारणलक्षणे निवेशनीयम् दण्डरूपादीनां तु अन्यथा सिद्धत्वात् घटं प्रति दण्डः कारणं कारणं नाम किम् चेत् कार्यनियतपूर्ववर्ति कारणं कार्यं घटः घटनियतपूर्ववृत्ति यदस्ति दण्डः घटकारणम् इति उच्यते। अत्र किञ्चित् सम्यगेव चिन्तनीयम्। अत्र वक्तव्यांशः बहु वर्तते, किञ्चित् चिन्तयामः। कार्यनियतपूर्ववर्ति कारणं घटनियतपूर्ववर्ति दण्डः भवति इति कृत्वा दण्डः घटकारणम् इति उच्यते। दण्डः घटकारणम् इति उच्यते। तत्र कार्यनियतपूर्ववर्ति इत्युक्ते एवम् उच्यते कार्यं प्रति नियतत्वे सति पूर्ववर्तित्वं नाम कार्यनियतत्वे सति कार्यपूर्ववर्तित्वम् इत्यर्थः। नियतञ्च तत् पूर्ववर्ती च नियतपूर्ववर्ती कार्यस्य नियतपूर्ववर्ती कार्यनियतपूर्ववर्ती तथा च कार्यनियतत्वे सति कार्यपूर्ववर्तित्वम् इति अर्थः आयाति। एकदा समन्वयः क्रियते, दण्डः वर्तते, तस्मिन् दण्डे घटनियतत्वम् अपि अस्ति, घटपूर्ववर्तित्वम् अपि अस्ति। घट उत्पत्ते प्राक् दण्डः भवेत् खलु, दण्डं विना घटस्य निर्माणं न भवति। तर्हि घट अव्यवहितपूर्वक्षणवृत्तित्वं दण्डे वर्तते, पुनश्च घटनियतत्वमपि विद्यते। तत्र किं नाम घटनियतत्वम् इति चेत् घटव्यापकत्वम् इति उच्यते। किं नाम घटव्यापकत्वम् इति चेत् घटसमानाधिकरण अत्यन्ताभाव अप्रतियोगित्वम्। घटः कार्यं, तदधिकरणं कपालं, तत्र कपाले दण्डो नास्ति इति प्रतीतिसाक्षिकाभावः न भवति। कपाले तावत् दण्डः स्वजन्यभ्रमिजन्यभ्रमिमत्वसम्बन्धेन विद्यते। स्वं दण्डः स्वजन्याभ्रमिः नाम चक्रभ्रमिः, तजन्याभ्रमिः नाम कपालभ्रमिः, सा च भ्रमिः कपाले विद्यते। तथा च स्वजन्यभ्रमिजन्यभ्रमिमत्वसम्बन्धेन दण्डः कपाले विद्यते, तस्मिन्नेव कपाले घटः कार्यं विद्यते। तथा च घटाधिकरणं कपालं, अत्र विद्यमानः यो अभावः इत्युक्तौ स्वजन्यभ्रमिजन्यभ्रमिमत्वसम्बन्धेन दण्डो नास्ति इति प्रतीतिसाक्षिकाभावः न भवति। कुतः? स्वजन्यभ्रमिजन्यभ्रमिमत्वसम्बन्धेन दण्डस्यैव तत्र घटाधिकरणे कपाले सत्त्वात्। किन्तु उदासीन अभावः पटाभावः, तत्प्रतियोगी पटः प्रतियोगित्वं पटे अप्रतियोगित्वरूपं नियतत्वं घटसमानाधिकरण अत्यन्ताभाव अप्रतियोगित्वरूपं नियतत्वं तावत् कुत्र अस्ति? दण्डे विद्यते इति कृत्वा घटनियतत्वमपि अस्ति, घटपूर्ववर्तित्वं च वर्तते इति कृत्वा तत्र घटकारणत्वम् आगतमिति समन्वयः।
इदानीं दलप्रयोजनं चिन्त्यते। कार्यनियतत्वम् इति दलं नास्ति, कार्यपूर्ववृत्तित्वम् इत्येतावदेव दलमस्ति। तथा सति को दोषः इति चेत् घटपूर्ववृत्तित्वं यथा दण्डे अस्ति, अलक्ष्ये रासभारौ अपि घटपूर्ववृत्तित्वम् अस्ति इति कृत्वा तत्र अतिव्याप्तिः, तत्परिहारार्थं घटनियतत्वम् इति उक्तं। नाम घटव्यापकत्वम् इति दलम् उक्तं। रासभः घटव्यापकः न भवति। घट अधिकरणे कपाले सर्वत्र कपाले रासभः न भवति इति कृत्वा रासभो नास्ति इति प्रतिसाक्षिक अभावः भवति। तत् प्रतियोगित्वमेव रासभे वर्तते। अप्रतियोगित्वरूपं व्यापकत्वं नियतत्वं तत्र रासभे नास्ति इति कृत्वा न अतिव्याप्तिः। इदानीम् इतोपि एकं दलम् अस्मिन् लक्षणे योजनीयम् इति कथयति। केवलं कार्यनियतपूर्ववृत्तित्वं कारणस्य लक्षणम् इति उच्यते चेत् न पर्याप्तम्, अतिव्याप्तिरूपदोषः भविष्यति। कुत्र चेत् दण्डरूपे अतिव्याप्तिर्भवति। कथम् इत्युक्ते दण्डः घटनियतः, दण्डः घटपूर्ववृत्तिः चेत् तर्हि दण्डरूपमपि घटपूर्ववृत्ति घटनियतं भवति इति कृत्वा घटनियतत्वे सति घटपूर्ववृत्तित्वं दण्डरूपे वर्तते इति तत्र अतिव्याप्तिः। तद्वारणार्थम् अनन्यतासिद्धत्वम् इति दलं किञ्चित् दीयते। अत्र दण्डरूपं घटं प्रति अन्यथा सिद्धं भवति, तथा च अनन्यतासिद्धत्वं दण्डरूपे नास्ति इति कृत्वा तत्र दण्डरूपे न अतिव्याप्तिः। तथा च कारणलक्षणं किं फलितम् इति चेत् अनन्यथासिद्धत्वे सति कार्यनियतत्वे सति कार्यपूर्ववृत्तित्वं किं कारणस्य लक्षणम् इति फलितम्। अत्रापि वाक्यार्थज्ञानं प्रति पदार्थज्ञानं कारणं। कारणं नाम किम् इति पृष्टे भवद्भिः कार्यनियतपूर्ववृत्ति इति उक्तं। किन्नाम कार्यम् इति चेत् उच्यते कार्यं प्रागभावप्रतियोगी इति। कार्यं लक्षयति कार्यमिति, प्रागभावप्रतियोगित्वं कार्यस्य लक्षणम्। कार्योत्पत्तेः पूर्वम् इह घटो भविष्यति इति प्रतीतिर्जायते। एतत् प्रतीतिविषयीभूतः यो अभावः सः प्रागभावः, तत् प्रतियोगी घटादिरूपं कार्यम्। कार्यं नाम प्रागभावप्रतियोगी। प्रागभावः इतः पूर्वं श्रुतः स्यात् भवद्भिः। अभावश्चतुर्विधः: प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावश्चेति इति सन्दर्भे भवद्भिः प्रागभावः इति शब्दः भवद्भिः श्रुतः स्यात्। किं नाम प्रागभावः इति चेत् सुलभः विषयः। घटोत्पत्ते पूर्वं घटस्य यः अभावः विद्यते स एव घटप्रागभावः इति उच्यते। स्पष्टं श्रोतव्यं। घट उत्पत्ते प्राक् घटस्य यः अभावः विद्यते सः एव घटप्रागभावः इति उच्यते। पश्यन्तु, तदेव अत्र समन्वयः क्रियते। कार्यं घटः, कार्यस्य घटस्य उत्पत्ते पूर्वं भवतां काचित् प्रतीतिर्भवति, इह घटो भविष्यति, तत्र घटः भविष्यति इति प्रतीतिर्जायते। श्रूयते भवताम्? श्रूयते। इति प्रतीतिर्जायते।
तथा च कार्यस्य घटस्य उत्पत्ते पूर्वम् इह इह नाम कपाले घटो भविष्यति इति प्रतीतिर्जायते। तत् प्रतीतिविषयीभूतः यो अभावः पूर्वं भवताम् अयं पाठः आगतः स्यात्। अतीतादिव्यवहारहेतुकालः इति सन्दर्भे नास्ति, अयं विषयः अत्र नास्ति। भवतु इह घटो भविष्यति इति प्रतीतिर्जायते घटस्य उत्पत्तेः प्राक्। तथाविधप्रतीत्या सिद्धः यः अभावः घटाभावः स एव घटप्रागभावः इति अस्माभिः उच्यते। तत्प्रतियोगी घटः प्रतियोगित्वं घटे इति कृत्वा घटे विद्यमानं कार्यत्वं नाम किम् इति चेत् घटप्रागभावप्रतियोगित्वं तदेव घटनिष्ठं कार्यत्वं। तथा च कार्यत्वं नाम प्रागभावप्रतियोगित्वम् इति अत्र उक्तम्। अस्तु, इदानीं करणं नाम किम्, असाधारणं कारणं करणं। कारणं नाम किम् इति चेत् कार्यनियतपूर्ववर्ती कारणं। कार्यं नाम किम् इति चेत् प्रागभावप्रतियोगी कार्यम् इति वर्णनं कृतम्। तत्र कारणलक्षणं यदा उक्तं तस्य विभागः नोक्तः। मध्ये कार्यं नाम किम् इति आशंका आगता इति कृत्वा तन्निरूप्य अवसरसङ्गत्या तन्निरूप्य पुनः कारणं कतिविधम् इति शिष्यस्य जिज्ञासा जायते। अतः तद्विषये इदानीम् उच्यते कारणं त्रिविधं समवायि असमवायि निमित्तभेदात् इति। कारणं त्रिविधं समवायिकारणम् असमवायिकारणं निमित्तकारणम् इति त्रिविधं कारणम् अस्ति। तदेव न्यायबोधिन्यां कारणं विभजते कारणमिति समवायिकारणम् असमवायिकारणं निमित्तकारणं चेति इति। समवायिकारणं नाम किम् इति चेत् तत्र तर्कसङ्ग्रहे यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणं। यथा तन्तवपटस्य पटस्य स्वगतरूपादेः इति। समवायिकारणं लक्षयति यत् समवेतमिति। यस्मिन् समवेतं तत् समवायेन सम्बद्धं यत् कार्यम् उत्पद्यते तत् समवायिकारणम्। उदाहरणं यथा तन्तवः पटस्य इति। तन्तुः समवायेन सम्बद्धं सत् पटात्मकं कार्यम् उत्पद्यते तत् तन्तवः समवायिकारणम् इति अर्थः। समवायसम्बन्धावच्छिन्न कार्यता निरूपित नवीन महाभागाः न श्रूयते। द्रव्यमेव समवायिकारणं। द्रव्ये द्रव्य अवयवाः समवायिकारणम्। अतः गुणादौ द्रव्यं गुणादावपि द्रव्यमेव समवायिकारणम्। एकनिमिषः, तेषां कनेक्टिविटी प्राब्लम् अस्ति। एकनिमिषः। इदानीं पश्यन्तु नवीन महाभाग।
श्रूयते श्रूयते अधुना एव श्रूयते। श्रूयते खलु? श्रूयते। इत्याशयेन आह पटश्च स्वगतरूपादेः इति समवायिकारणम् इत्यनुसज्यते। अत्र किञ्चित् सम्यक् आलोचयामः। कार्यकारणभावः कथं चिन्तनीयः इति चेत् काचित् प्रक्रिया अस्ति। आदौ कार्यत्वेन अभिमतपदार्थः कः इति ज्ञातव्यं, कारणत्वेन अभिमतपदार्थः कः इति आदौ ज्ञातव्यं। तत्र समवायिकारणम् इदम् इति कथं वा अवगन्तुं शक्यते चेत् पश्यन्तु, उदाहरणं कथयामि। पटः कार्यत्वेन अभिमतपदार्थः, तन्तुः कारणत्वेन अभिमतपदार्थः। अत्र पश्यन्तु, तन्तुः तादात्म्यसम्बन्धेन यत्र विद्यते, तादात्म्यं नाम अभेदः इति अर्थः स्वीक्रियताम्। तन्तुः अभेदसम्बन्धेन यत्र विद्यते, कुत्र विद्यते? तन्तौ एव विद्यते, स्वस्मिन्नेव स्वस्य अभेदः भवति। तर्हि कारणं तन्तुः, तत् कारणं तादात्म्यसम्बन्धेन कुत्र भवति इति चेत् तन्तौ एव भवति। अत्र तन्तौ पटः कार्यं जायते केन सम्बन्धेन इति चेत् समवायसम्बन्धेन। तर्हि येन सम्बन्धेन कार्यं जायते सः सम्बन्धः कार्यता अवच्छेदकसम्बन्धः। इदानीं तन्तौ पटः जायते केन सम्बन्धेन? समवायसम्बन्धेन। अतः सः सम्बन्धः समवायसम्बन्धः कार्यता अवच्छेदकसम्बन्धः इति उच्यते। तर्हि पटः कार्यं, पटे कार्यता अस्ति, सा कार्यता पटनिष्ठा कार्यता, सा च कार्यतावच्छेदकसमवायसम्बन्धावच्छिन्ना कार्यता। तथा च समवायसम्बन्धावच्छिन्ना पटत्वावच्छिन्ना पटनिष्ठा या कार्यता, तन्निरूपिता कारणता तन्तुनिष्ठा कारणता, सा च कारणता तादात्म्यसम्बन्धावच्छिन्ना भवति चेत् सा कारणता एव समवायिकारणता इति उच्यते। सम्यक् अवगन्तव्यं, यत्र कार्यं समवायसम्बन्धेन जायते, कारणं तादात्म्यसम्बन्धेन भवति, तथाविधं कारणं समवायिकारणमिति झटिति अनुवक्तव्यं। तथा च समवायसम्बन्धेन कार्यं प्रति तादात्म्यसम्बन्धेन यत् कारणं तदेव समवायिकारणम् इत्यर्थः। तथा च तदेव निष्कृष्य किञ्चित् परिष्कृत्य वक्तव्यं भवति अस्माभिः। समवायसम्बन्धावच्छिन्न कार्यत्वावच्छिन्न कार्यता निरूपित, तादात्म्यसम्बन्धावच्छिन्न कारणताश्रयत्वं समवायिकारणत्वम् इति अर्थः। अस्तु, इदानीम् अत्र पङ्क्त्यर्थं चिन्तयामः। यत् समवेतं सत् कार्यम् उत्पद्यते तत् समवायिकारणम् इति उक्तम्। पश्यन्तु, यत् समवेतम् इत्यस्य विग्रहः यस्मिन् समवेतम् इत्यर्थः। तथा च यस्मिन् तन्तौ समवेतं सत् समवायसम्बन्धेन विद्यमानं सत् कार्यं पटः उत्पद्यते चेत् तर्हि तथाविधं पटं प्रति तत् नाम तन्तुः समवायिकारणम् इति अर्थः। तथा च पङ्क्तिसमन्वयः क्रियते। यस्मिन् समवेतं सत् नाम तन्तौ समवेतं समवायेन सम्बद्धं सत् कार्यं पटः उत्पद्यते, तर्हि तत् नाम तन्तुः पटं प्रति समवायिकारणम् इत्यर्थः। तदेव उदाहृतम् अत्र तन्तवपटस्य समवायिकारणं वर्तते तन्तुः इति।
तन्तुषु समन्वय क्रियते यस्मिन् नाम तन्तौ समवायेन सम्बद्धं यत् पटात्मकं कार्यम् उत्पद्यते तत् तन्तवः समवायिकारणम् इत्यर्थः। एतद् विशेषरूपेण अस्माभिः चिन्तितं तन्तुः पटः इति। सामान्यरूपेण कथं वक्तव्यं समवायसम्बन्धावच्छिन्नकार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्नकारणत्वं समवायिकारणत्वं नाम विशेषतः कार्याणां प्रवेशम् अकृत्वा सामान्यतः वक्तव्यं समवायसम्बन्धेन कार्यं प्रति तादात्म्यसम्बन्धेन यत् कारणं तत् समवायिकारणम् इत्यर्थः। अत्र अन्यत्र उदाहरणं स्वीकृत्य समन्वयः क्रियते। समवायसम्बन्धेन श्रूयते खलु भवताम्? श्रूयते श्रूयते। समवायसम्बन्धेन कार्याधिकरणे घटाधिकरणे कपालादौ कपालादिकं केन सम्बन्धेन भवति? तादात्म्यसम्बन्धेन भवति। तादात्म्यसम्बन्धेन कपालाधिकरणे कपाले समवायसम्बन्धेन घटात्मकं कार्यं जातं चेत् तर्हि घटं प्रति कपालं समवायिकारणम् इत्यर्थः। तस्य निष्कर्षरूपं कथयिष्यति अत्र। समवायसम्बन्धावच्छिन्न घटत्वावच्छिन्न कार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न कारणताश्रयत्वं किं कपालादौ विद्यमानं समवायिकारणत्वम् इति अर्थः। इतोपि किञ्चित् अत्र योजयति। द्रव्यमेव समवायिकारणम् इति आदौ चिन्तनीयं। 9 अथवा 7 पदार्थेषु किं समवायिकारणं भवितुमर्हति? द्रव्यगुणकर्मसामान्यविषयसमवायाभावाः इति 7 पदार्थाः सन्ति। तेषु पदार्थेषु किं समवायिकारणं भवति इति चेत् द्रव्यमेव इति। कुत्र किं कीदृशकार्यं प्रति द्रव्यं समवायिकारणम् इति चेत् द्रव्यं प्रति द्रव्यं समवायिकारणं भवति। गुणं प्रत्यपि किं द्रव्यं समवायिकारणं भवति। कर्म प्रत्यपि द्रव्यं समवायिकारणं भवति। तथा च द्रव्यगुणकर्माणि जन्यभावाः इति नाम। भावाः 6 आहत्य 7 पदार्थाः। तत्र 7मः पदार्थः अस्ति अभावः। अन्ये 6 भावाः भवन्ति। तत्र मध्ये केचन नित्यभावाः केचन जन्यभावाः सन्ति। नित्यभावाः के? सामान्यं विशेषः समवायः। एते 3 नित्यभावाः। द्रव्यं गुणः कर्म एते 3 पदार्थाः जन्यभावाः। तेषु जन्यभावेषु नाम द्रव्यं प्रति गुणं प्रति कर्म प्रति कारणमस्ति किं? द्रव्यं समवायिकारणम् इति। जन्यभावत्वावच्छिन्नं प्रति समवायसम्बन्धेन जन्यभावं प्रति तादात्म्यसम्बन्धेन द्रव्यमेव कारणमिति कृत्वा जन्यभावेषु द्रव्यगुणकर्मसूत्रेषु द्रव्यमेव समवायिकारणं। कथम् इति चेत् घटं प्रति तदवयवः कपालं द्रव्यं कारणं भवति इति कृत्वा द्रव्यं समवायिकारणं। गुणं प्रति रूपादिकं प्रति घटः समवायिकारणम् अथवा पटरूपं प्रति पटः समवायिकारणं भवति इति कृत्वा गुणं प्रत्यपि समवायिकारणं द्रव्यं क्रियां प्रत्यपि समवायिकारणं द्रव्यम् इति सूचयितुमेव किमिति उक्तं? पटश्च स्वगतरूपादेः। पटगतरूपं प्रति गुणं प्रति अथवा क्रियां प्रति कारणं पटः समवायिकारणं पटः इति सूचयितुमेव द्वितीयम् उदाहरणं स्वीकृतम्। अतः गुणादावपि द्रव्यमेव समवायिकारणमित्याशयेन पटश्च स्वगतरूपादेः इति समवायिकारणम् इत्यनुसज्यते। तन्तवः पटस्य इति उच्यते। इतोपि किञ्चित् योजनीयं। तन्तवः पटस्य समवायिकारणम्। पटश्च स्वगतरूपादेः स्वगतरूपादेः समवायिकारणं पटः इति एवं वाक्यार्थः सम्पादनीयः इति तत्र आशयः। तथा च यत्समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम् इति कारणं त्रिविधं
समवायिकारणम् असमवायिकारणं निमित्तकारणम् इति त्रिविधं कारणमस्ति। इतः परम् असमवायिकारणम् भोः उच्यतां श्रीमद्भिः। अनुवर्तयामः वा अत्र स्थापयामः वा? इतोपि 15 निमेषाः सन्ति, भवतां सौकर्यानुगुणं कर्तुं शक्नुवन्ति। अस्तु, इतोपि किञ्चित् उच्यते भवतु। कार्येण कारणेन वा सह एकस्मिन् अर्थे समवेतं सत् कारणम् असमवायिकारणम्। यथा तन्तुसंयोगः पटस्य, तन्तुरूपं पटरूपस्य। अत्र लक्षणद्वयम् उच्यते। कार्येण सह एकस्मिन् अर्थे समवेतं सत् कारणं तत् प्रथमम् असमवायिकारणम्। कारणेन सह एकस्मिन् अर्थे समवेतं सत् कारणं द्वितीयम् असमवायिकारणम्। अत्र असमवायिकारणलक्षणद्वयम् उच्यते। अतः क्रमेण अस्माभिः यथा पूर्वं परापरव्यवहार असाधारणकारणे परत्वापरत्वे इति लक्षणद्वयमपि मिलित्वा यथा एकवाक्येन पूर्वम् उक्तं, तथैव अत्रापि एकवाक्येन लक्षणद्वयम् उच्यते। अत्र कार्येन सह एकस्मिन् अर्थे समवेतं सत् कारणं प्रथम असमवायिकारणस्य लक्षणं, कारणेन सह एकस्मिन् अर्थे समवेतं सत् कारणं द्वितीय असमवायिकारणस्य लक्षणं। क्रमेण एकैकस्यापि असमवायिकारणलक्षणस्य एकैकमपि उदाहरणं। प्रथम असमवायिकारणस्य उदाहरणं तन्तुसंयोगः पटस्य इति। द्वितीय असमवायिकारणस्य उदाहरणं तन्तुरूपं पटरूपस्य इति। इदानीम् अत्र न्यायबोधिनी पठ्यते। कार्येन सह एकस्मिन् अर्थे समवेतं सत् यत् कारणं तत् असमवायिकारणम् इत्यन्वयः। कारणेन सह एकस्मिन् अर्थे समवेतं सत् यत् कारणं तत् असमवायिकारणम् इति। श्रूयते वा? श्रूयते श्रूयते। विना वीडियोपि पाठयितुं शक्यन्ते भवद्भिः। श्रूयते वा भवताम्? श्रूयते श्रूयते। इति अन्वयः। तत्र कारणेन इत्यस्य स्वकार्यसमवायिकारणेन इति एवं योजना कर्तव्या। तर्हि सम्यक् तदपि योजयित्वा पठामः। स्वकार्यसमवायिकारणेन सह एकस्मिन् अर्थे समवेतं सत् कारणम् असमवायिकारणं नाम द्वितीयम् असमवायिकारणम् इत्यर्थः। इदानीम् अस्माभिः पूर्वं चिन्तितं कार्यकारणभावः कथं चिन्तनीयः इति चेत् एका प्रक्रिया उक्ता। आदौ कार्यं किमिति ज्ञातव्यं, कारणं किमिति ज्ञातव्यं, कारणं केन सम्बन्धेन कुत्र अस्ति इति ज्ञातव्यं, तत्र कार्यं केन सम्बन्धेन जायते इति इमे अंशाः तत्र अवलोकनीयाः सन्ति। तत्र पश्यन्तु, इदानीं प्रथमम् असमवायिकारणं चिन्तयामः। तन्तुसंयोगः पटस्य इति अस्ति। पटस्य असमवायिकारणं तन्तुसंयोगः इति अर्थः अस्य। पश्यन्तु, कारणं तन्तुसंयोगः, कार्यं पटः। तर्हि तन्तुसंयोगः
संयोगो नाम गुणः कस्य तन्तोः एव संयोगः तर्हि तन्तुसंयोगः समवायसम्बन्धेन कुत्र भवति तन्तौ भवति तत्रैव तन्तौ पटः कार्यं जायते केन सम्बन्धेन समवायसम्बन्धेन तथा च समवायसम्बन्धेन पटात्मककार्यं प्रति समवायसम्बन्धेन तन्तुसंयोगात्मकं कारणम् असमवायिकारणम् इत्यर्थः यत्र पूर्वं सम्यक् अवलोकनीयम् यत्र कार्यतावच्छेदकसम्बन्धः समवायसम्बन्धः कारणतावच्छेदकसम्बन्धः तादात्म्यसम्बन्धः भवति तत्र समवायिकारणम् यत्र कार्यतावच्छेदकसम्बन्धः समवायसम्बन्धः कारणतावच्छेदकसम्बन्धोऽपि समवायसम्बन्धः भवति तत्र तथाविधं कारणं प्रथमम् असमवायिकारणम् इत्यर्थः तथा च निष्कृष्टं लक्षणं किं भवति इति चेत् समवायसम्बन्धावच्छिन्न कार्यता निरूपित समवायसम्बन्धावच्छिन्न कारणताश्रयत्वं प्रथम असमवायिकारणत्वम् इति अर्थः पश्यन्तु पुनरेकवारम् उच्यते समवायसम्बन्धेन कारणत्वेन अभिमतः तन्तुसंयोगः कुत विद्यते तन्तौ विद्यते तत्रैव तन्तौ कार्यत्वेन अभिमतः पटः समवायसम्बन्धेन जायते इति कृत्वा तथाविध पटं प्रति समवायसम्बन्धेन पटं प्रति समवायसम्बन्धेन तन्तुसंयोगः असमवायिकारणम् इत्यर्थः अत्र यद्यद् जन्यद्रव्यमस्ति तत्र सर्वत्रापि स्वावयवसंयोगः नियमेन असमवायिकारणं भवति इति कृत्वा कथयति पटं प्रति तन्तुसंयोगः असमवायिकारणमिति जन्यद्रव्यमात्रे अवयवसंयोगस्यैव असमवायिकारणत्वात् पटात्मकं यत् जन्यद्रव्यमस्ति तत्कार्ये तदवयवः यः तन्तुः तत्संयोगः एव असमवायिकारणं भवति इति कृत्वा दर्शयति यथा तन्तुसंयोगः पटस्य इति इदानीं मूलोक्तलक्षणस्य उपरि समन्वयं कुर्मः कार्येन पटेन सह एकस्मिन् अर्थे तन्तौ पटः यस्मिन् अर्थे वर्तते तन्तौ तस्मिन्नेव तन्तौ विद्यते समवायसम्बन्धेन विद्यते यत् कारणं तन्तुसंयोगः सः पटं प्रति असमवायिकारणम् इत्यर्थः पुनरेकवारं पङ्क्तिसमन्वयः क्रियते पटात्मककार्येण सह एकस्मिन् अर्थे तन्तौ समवेतं सत् समवायसम्बन्धेन वर्तमानं सत् पटात्मकं कार्यं प्रति तन्तुसंयोगात्मकं कारणम् असमवायिकारणम् इत्यर्थः द्वितीयम् असमवायिकारणं कारणेन सह अत्रापि चिन्तनं कर्तव्यम् अद्य एतावत् उक्त्वा विरम्यते नमस्कारः भोः धन्यवादाः श्वः एवमेव 2:30 स्थापयामः भवद्भिः यः उक्तम् अहं वदामि इति समयनिर्णयः अस्मिन्नेव समये भवतु तर्हि तथा स्थापयामः मुकुन्दाचार्यान् संयोजकवर्यान् सम्प्रार्थये धन्यवादसमर्पणाय नमस्ते भाई अद्यतन कार्यक्रमस्य स्वीयवचसा अस्मान् अनुग्रहं कृतवद्भ्यः शङ्करशेखरेन्द्र सरस्वती विश्वमहाविद्यालयस्य प्रधान अध्यक्षपदवीम् अलङ्कृतवद्भ्यः श्री आर् नवीन् महाभागेभ्यः हार्दिकान् धन्यवादान् व्याहरामि एवम् अन्येषां छात्राणाम् अध्यापकानां च धन्यवादान् व्याहृत्य विरमामि धन्यवादाः श्वः सार्धद्विवादनवेलायां वयं मिलामः धन्यवादः एतावता समाप्यते प्रश्नाः सन्ति चेत् वाट्सप् मध्ये पृच्छन्तु इति सम्प्राप्य विरमामि